श्रीमते रामानुजाय नमः, श्रीमते निगमांत महादेशिकाय नमः, श्रीमते श्रीरंगरामानुज महादेशिकाय नमः, श्रीमते श्रीवराह महादेशिकाय नमः, श्रीमते श्रीमुकुंदगुरवे नमः, श्रीमते श्रीपद्मनाभगुरवे नमः। गुरुभ्यस्तद्गुरुभ्यश्च नमो वाकमधीमहे मृणीमहे च तत्राद्यो दंपती जगतां पती। येलातुङ्गस्तनगिरितटी सुप्तमुद्बोध्य कृष्णं पारार्थ्यं स्वं श्रुतिशतशिरःसिद्धमध्यापयन्ती। शोचिष्टायां स्रजनिगलितं याबलात्कृत्य भुङ्क्ते गोदातस्यै नमजिदमिदं भूय एवास्तु भूयः। नमः सभायै, शुभकृत्वर्षीय तृपावई उपन्यासे गोदावचसुधा इत्याख्य उपन्यासे अद्यतनपद्यं भवति त्रयोदशपद्यं पुल्लिन वाय कीण्डाणि पुल्ला अरक्कने इति। गोपकन्याः एकैकस्याः अपि गोपिकायाः गृहं गत्वा व्रतस्य कृते ताः उद्बोधयत्यः सन्ति। इदानीं कस्याश्चित् गृहं प्राप्तवत्यः या एवं चिन्तयति, कृष्णं वशीकर्तुं मयि सौन्दर्यं वर्तते, मयि शोभा वर्तते, तर्हि स एव अत्र आगच्छतु। किमर्थं मया गन्तव्यम् इति तया चिन्तितं स्यात्। एवं वर्तमानां ताम् आह्वयन्ति गोपकन्याः अनेन पद्येन। भगवतः चेष्टितानि स्मारयित्वा एव उद्बोधनं भवति। यत्किमपि क्रियते तत् भगवदनुभवाय भगवदनुभवं स्मर्तुम् अथवा स्मारयितुम्। पद्यम् एवं भवति, पुल्लिन् वाय् कीण्डानै पोल्ला अरक्कनै किळ्ळिक्कळैन्दानै कीर्त्तिमै पाडिप्पोय् पिळ्ळैगळेल्लारुम் பாவைக்களம் புக்கார் வெள்ளி எழுந்து வியாழனுறங்கிற்று உள்ளும் சிலம்பினகான் போதரிக் கண்ணினாய் குள்ள குளிர குடைந்து நீராடாதே பள்ளிக் கிடத்தியோ பாவாய் நீ நன்னாளால் கள்ளம் தவிர்ந்து கலந்தேலோரும்பாவாய். புள்ளின் வாய் கீண்டானை பொல்லா அரக்கனை கிள்ளி களைந்தானை கீர்த்திமை வாடி போய் பிள்ளைகள் எல்லாரும் பாவைக்களம் புக்கார் வெள்ளி எழுந்து வியாழன் உறங்கிற்று. வெள்ளி எழுந்து வியாழன் உறங்கிற்று. புள்ளும் சிலம்பினகான் போதரிக் கண்ணினாய் குள்ள குளிர குடைந்து நீராடாதே பள்ளி கிடத்தியோ பாவாய் நீ நன்னாளால் கள்ளம் தகர்ந்து கலந்தேலூரம்பாவாய். ஏகஸ்மின் பத்தியே கிருஷ்ணானுபவாக ஆசீத், அந்யஸ்மின் ராமாவ ராமாவதாரஸ்ய விஷயः அதுவா ராமானுபவாக. அத்ர தூ த்வயோரபி ஸ்மிருதிஹி ஜாயதே. புள்ளின் வாய் கீண்டானை, புள் பக்ஷி, கிருஷ்ணாவதார சமயே கம்சஹ கிருஷ்ணஸ்ய மாதுலஹ கிருஷ்ணம் மாரயித்தும் ராட்சசான பிரேஷித்தவான், துர்ஜனான பிரேஷித்தவான். தேஷு பகாசுரஹ பகரூபே வர்த்தமானஹ கோபி
कंसस्य जनः सः आगतः कृष्णं मारयितुं। कृष्णः बालः सन्नपि तं बकं तस्य मुखं भित्वा एव बकं मारितवान्। पुळ्ळिन्वाय् कीण्डाने तदनन्तरं रामस्मरणं उल्ला अरक्कनि किळ्ळि कळैन्दाने कीर्तिमे पाडि ओय् उल्ला अरक्कन् अरक्कन् राक्षसः रावणः किळ्ळि कळैन्दाने इत्युक्ते अनायासेन मारितवान् इति। तस्य हि दश मुखानि अवर्तन्त एकैकं मुखमपि चित्वा यदा वयं पुष्पचयनसमये अनायासेन पुष्पं चिनुमः तद्वत् रामः रावणस्य आननानि चित्वा तम् अनायासेन मारितवान् इति। उल्लारकने किळ्ळि कळैन्दाने कीर्तिमे वाडिपोय् रामः कृष्णः द्वावपि श्रीमन्नारायणस्य अवतारविशेषः। अत एव एवं न चिन्तय रामः अन्यः कृष्णः अन्यः इति। अत एव कृष्णं रामं तयोः कीर्तनं कुर्मः कीर्तिमै पाडिपोय् कीर्तिं गायाम। किमर्थं रामस्य कीर्तनं कर्तव्यम्? यतोहि रावणः राक्षसोत्तमः इति वक्तुं शक्यते। स रावणः अपि रामं प्रशंसितवान्। शत्रोः प्रख्यातवीर्यस्य रञ्जनीयस्य विक्रमैः पश्यतो युद्धलुप्तोऽहं कृतः का पुरुषस्त्वया। युद्धकाण्डे रामः बहुपराक्रमेण पराक्रमशाली भूत्वा रावणेन सह युद्धं कृतवान्। रावणः तत् सोढुं न शक्तवान्। एकदा तस्य सारथिः रथम् अन्यत्र नीतवान्। रावणः कुपितः, किमर्थम् एवं कृतवान् इति। तदा वदति सारथिं प्रति, शत्रोः प्रख्यातवीर्यस्य रामस्य रञ्जनीयस्य विक्रमैः, अहो बहु रमणीयं वर्तते रामस्य युद्धकरणं, युद्धशैली बहु रमणीया वर्तते, पराक्रमशाली अयम् इति रावणः रामं भगवन्तं रामं प्रशंसति। वयमपि कुर्मः, इदानीं वयं सर्वेपि कुर्वत्यः गच्छामः। त्वम् इदानीं शेषे, एतत् न साधु। கீர்த்திமை பாடிப்போய் பிள்ளைகள் எல்லாரும் பாவை கிளம்புக்கார். அந்நாக சர்வாக அப்படி ராமகிருஷ்ணயோ நாம சங்கீர்த்தனம் கிருத்வா ஏவ பாவை களம். பாவை களம் இத்துக்கே சம்பர்க்க ஸ்தலம். சர்வேபி தத்ர சர்வாபி தத்ர மிலித்வா ஏகத்ர பவந்தி தத் தத் ஸ்தலம் ஹி பாவை களம். एवं वदन्ति रामकृष्णयोः नामसङ्कीर्तनं कृत्वा एव सर्वाः अपि बालिकाः गोपकन्याः तत् स्थलं प्रविशन्त्यः वर्तन्ते। अपि च वळ्ळि एळुन्द् व्याळम् उरङ्गिट्टु। वळ्ळि वळ्ळि इत्युक्ते शुक्रः। एतत् ज्योतिषशास्त्रविषयः। तत्समये
एषः सम्भवः जातः शुक्रस्य उदयः जातः शुक्रोदयः जातः अनन्तरं गुरोः गुरुः अस्तं गतवान् शुक्रः उदितवान् गुरुः अस्तं गतवान् एतदपि प्रभातवेलायाः चिह्नं लक्षणम् इति तर्हि अन्तस्था सा च बालिका एवं परिहसति अहो यूयं सर्वदा कृष्णमेव स्मरन्ति सर्वदा राममेव स्मरन्ति सदा पश्यन्ति सूरयः इति श्रुतिर्वदति यूयं सदा स्मरन्ति कृष्णम् इति अत एव सर्वाण्यपि नक्षत्राणि युष्माकं शुक्रवत् गुरुवत् एव दृश्यन्ते अतः न तत् प्रभातवेलायाः चिह्नम् इति पुनः बहिः तिष्ठन्त्यः गोपिकाः कन्याः एवं वदन्ति उल्लुं सिलम्बिनकान् पूर्वमेव पक्षिणः यः शब्दः सः उक्तः प्रभातवेलायाः लक्षणया चिह्नम् इति इदानीं ते च पक्षिणः बहुशब्दं कुर्वन्ति तत्तु प्रभातवेलायाः आद्य प्रभातवेलायामपि आद्यवेला इति भाव्यते इदानीं प्रभातवेला अपि सम्यक् जाता अतः पक्षिणामपि शब्दः अधिकतया वर्तन्ते पोदरि कण्णिनाय् पोदु अरि कण्णि इत्युक्ते नयनं यस्य सुन्दरं यस्याः नयनं सुन्दरं वर्तते यस्याः नयनसौन्दर्यं वर्तते पोदु अरि पोदु पुष्पम् अरि मृगः हरिणी इति एकः अर्थः भवति पुष्पैव हरिणी इव तस्याः नयनं वर्तते अथवा अरि इत्युक्ते भ्रमरः भ्रमरः कृष्णः सन् पाटलपुष्पम् अथवा कस्मिंश्चित् रमणीय पुष्पे तिष्ठति चेत् तत् यथा भासेत् तद्वत् तव नयनं तद्वत् तव नयनम् इति तस्याः प्रशंसनं कुर्वन्ति तस्याः प्रशंसां कुर्वन्ति ओदरि कण्णिनाय् लोके एवं वर्तते किमपि कार्यं करणीयं चेत् केनापि कयापि आदौ प्रशंसा कर्तव्या अहो भवान् महान् भवान् पराक्रमशाली भवती सुन्दरी भवती बुद्धिशालिनी एवम् आदौ वक्षामश्चेत् तेषामपि कुतूहलम् उदेति अस्तु किं कर्तव्यं वद इति उत्तरं ददति इदानीं सा च गोपकन्या सन्तुष्टा जाता पोदरिकन्निना इति उक्तमात्रे सन्तुष्टा जाता सा पृच्छति अस्तु किं कर्तव्यं मया वद वदतु कुळ्ळ कुळिर कुडैन्द नीराळादे पळ्ळि किडत्यो इदानीं मार्गशीर्षकमासः
वर्तते, शैत्यं वर्तते, तथापि अस्माभिः स्नानं कर्तव्यम्, अस्माभिः स्नानं कर्तव्यं खलु। तदपि कथं कर्तव्यं? कुल्लकुलिर शीतं जलं, शीते जले एव अस्माभिः स्नानं कर्तव्यं, यतोहि शरीरस्य तापः यत् यः वर्तते तस्य शमनं भवेत् इति हेतोः, इति कारणात्। अत्र कुल्लकुलिरकोडिनीराडयते इत्युक्तमात्रे आचार्याणां श्रीमद्रामायणे वर्तमानः विषयः स्मर्यते। भरतः पादुकां स्वीकृत्य पादुके स्वीकृत्य चित्र नन्दीग्रामे एव सन् राज्यं राज्यपरिपालनं करोति। तदा सः प्रातःकाले एव उत्थाय सरयूनद्यां शीतजले स्नानं कृतवान् इति चिन्तयित्वा रामस्य विस्मयः जातः। अहो कथं भरतः प्रासादे बहु सौख्यं वर्तते खलु, जनाः परिचर्यां कर्तुं जनाः वर्तन्ते, तत्र भटाः वर्तन्ते, सेवकाः वर्तन्ते, तान् सर्वमपि तत्सर्वमपि विहाय इदानीं भरतः वने सुखं त्यक्त्वा अहो सरयूनद्यां स्नानं करोति। अत्यन्तसुसंवृद्धः सुकुमारसुखोचितः सुख उचितः कथं त्वपाराधेषु पररादेषु, इदानीं टङ्कनं तावत् सम्यक् नास्ति, परराध्रेषु कथं तु परराध्रेषु सरयुम् अवगाहते, सरयुम् अवगाहते, कथं सः सरयुम् अवगाहते, अवगाहनम् इत्युक्ते सम्यक् निमज्जनं कृत्वा स्नानं कर्तव्यं, नद्यां सम्यक् निमज्जनं कृत्वा। वयं नगरे किं करिष्यामः, नगरे ओ बकेट् इति उच्यते, तस्मादेव जलं स्वीकृत्य स्नानं कुर्मः, तत् उचितं न, अधमस्नानं तत्, निमज्जनस्नानं तदेव उत्तमं स्नानमिति। रात्रेषु पररात्रेषु कथं भरतः अस्यां प्रभातवेलायां रात्रेः परभागः तस्मिन् सः कथं स्नानं करोति इति सुख उचितः। यानि सुखानि वर्तन्ते प्रासादे तानि सर्वानपि विहाय इदानीं भरतः कष्टम् अनुभवति इति रामस्य चिन्तना। अस्तु, प्रकृतम् अनुसरामः। पळ्ळिक्रीडत्यो स्नानं विहाय त्वम् इदानीं शयनं कुर्वती अस्ति, एवं स्यात्। कृष्णः पूर्वमेव तत्र आगतवान्, आगत्य तस्यां शय्याजामेव सः आसीत्, अतः एव तव मनः न प्रसीदति तां च शय्यां त्यक्तुं। पावाय् नी, पावाय् पावाय् इत्युक्ते सुन्दरी, सुन्दरी इति, नन्नाळाल् कळ्ळं तविर्ந்து कलन्देलो निम्बावाय्, एतत्क्षणमेव उचितं क्षणम्, एतद्दिनं सुदिनम्, अतः कळ्ळं तविर्ந்து, कळ्ळम् इत्युक्ते
रहस्येन किमपि कुर्मश्चेत् तत् कल्लम् उच्यते। यथा मनसि किमपि चिन्तयित्वा वाचा किमपि अन्यत् वदनम्। एषा बालिका या अन्तः तिष्ठति कृष्णानुभवेन कृष्णानुभवाय किमपि कुर्वती अस्ति इति भावयन्ति बहिस्थ बहिः वर्तमानाः कन्याः। ते वदन्ति ताः वदन्ति यदि एकाकिनी भूत्वा कृष्णम् अनुभवामि एताः बालिकाः याः बहिः तिष्ठन्ति ताः किमपि उक्त्वा प्रेषयामि प्रेषयित्वा कृष्णम् एकाकिनी अनुभवामि इति यदि कळ्ळं वर्तते त्वयि तर्हि तत् त्यज कळ्ळं तगन्द् कलन्द् एलोरनुभवाय अस्माभिः सह आगच्छ। वयं सर्वाः अपि मिलित्वा एव कृष्णम् अनुभवामः इति ताम् आह्वयन्ति उपकन्याः। अत्र स्वापदेशे पुळ् इति बकः खलु वञ्चकः बकः खलु वञ्चकः आचार्याः भगवत् विद्यमानान् शिष्यान् जयन्ति इत्युक्ते तत्र तेषु विद्यमानां वञ्चकबुद्धिं निवारयन्ति। पुल्ला अरक्कनै कळ्ळि कळैन्दाने रावणः अस्माकम् अन्तः एव वर्तते। दशेन्द्रियाणि सन्ति मनः अपि सन्ति अस्ति दश इन्द्रियाणि अपि दशमुखानि इव आचार्याः जितेन्द्रियाः तेषाम् इन्द्रियाणि जितवन्तः। कीर्तिमै पाडिपोय् आचार्याणां स्तुतिं गायामः। वयं सर्वेपि पावैक्कळम् इत्युक्ते एकत्र सम्भूय तत्र आचार्यकीर्तनं कुर्मः अस्माभिः कर्तव्यमिति। वेळ्ळि एळुन्द् व्याळन् उरङ्गिट्टु एतत्तु लौकिकविषये या स्पृहा आसीत् सा इदानीं शान्ता प्रशमिता। भगवद्विषये या मतिः जाता सा इदानीं सम्यक् उदिता इति भावः। पुळ्ळं सिलम्बिनकान् कळ्ळं तगन्द् सर्वेपि शिष्याः पक्षिणः इव जातसन्तोषाः आचार्यं प्रति इदानीं सन्तोषेण शब्दं कृत्वा धावन्ति इति भावः। कळ्ळं तगन्द् कळ्ळम् इत्युक्ते अत्र किं तत् कळ्ळं भवति अस्माकं कृते वदति महाभारतं योऽन्यथा सन्तमात्मानम् अन्यथा प्रतिपद्यते किं तेन न कृतं पापं चोरेणात्मापहारिणा। एष जीवात्मा परमात्मनः दासभूतः न कदापि जीवात्मा स्वातन्त्र्यम् अर्हति। एवं सति यः कोऽपि अहं स्वतन्त्रः इति चिन्तयित्वा इति मत्वा आत्मानमेव अपहरति आत्मनः एव चौर्यं करोति स एव बृहच्चोरः इति भावः। अनेन तेन
किं वा पापं न आचरितं तर्हि सर्वाण्यपि पापानि सः आचरति इति हि वर्तते। तदेव कळ्ळम् अस्माकं कृते स्वापदेशे तत् अस्माभिः त्यक्तव्यं तद्भावना त्यक्तव्या। वयं तु परमात्मनः परतन्त्राः स्वातन्त्र्यं न अर्हामः। तत् परित्यज्य भागवतगोष्ठ्यां भागं स्वीकृत्य भगवन्तम् अनुभवामः। स एव स्नानं कुळ्ळकुळिरकुडयन्द् स एव तदेव स्नानं भवति। भागवतैः सह यदा भगवतः अनुभवः प्राप्यते तदेव आनन्दसागरः, तस्मिन् स्नानं प्राप्स्यामः इति भावः। ऐतिह्यविषये नन्नाळ् इत्युक्ते सुदिनं। श्रीरङ्गक्षेत्रे पेरिय तिरुनाळ् इति हि अध्ययन उत्सवे तत्र वैकुण्ठ एकादशी भवति खलु, यदा राप्पत् इति उत्सवः आरभते तस्मिन् दिने एकादशी खलु, अद्य एकादशी व्रतम् आचरणीयं, न किमपि खादितव्यम् इति अस्माभिः चिन्त्यते। पराशरभट्टार्याणां माता अपि तस्याः अपि नाम आण्डाल् इति, सा एकादश्याम् उपवासं स्वीकृत्य अग्रिमदिने द्वादश्यां श्रीपादतीर्थं स्वीकर्तुं पराशरभट्टार्यं चोदितवती। तर्हि पराशरभट्टार्यः एवम् उक्तवन्तः, पराशरभट्टार्याः एवम् उक्तवन्तः, किम् एतत् एकादशी द्वादशी इति? सर्वदा भगवदनुभवे वर्तमानस्य एकादशी द्वादशी एतयोः स्मृतिरायाति वा? बलात् हठात् तत् स्मृत्वा तस्य आचरणं कर्तव्यं वा? अपि च एकादश्यां यदि उपवासं कुर्मः तर्हि भगवदनुभवे अस्माकं शक्तिर्न विद्येत इति तेषां भावना आसीत्। अस्य अर्थः एवं न, एकादशी व्रतं न अनु न स्वीकर्तव्यम् एवं न, एकादश्यां व्रतम् अनुष्ठेयम्, उपवासः कर्तव्यः। किन्तु तेषां स्थितिः एवम् आसीत् भगवदनुभवे, अतः एवम् आसीत् तेषां मतिः इति अस्मिन् विषये। नन्नाळ् इत्युक्ते ऐतिह्यम् एतत् स्मर्यते। अस्तु, अग्रिममुद्रणे वयं चतुर्दशपद्यस्य अर्थं पश्यामः। धन्यवादाः। श्रीमत्यै गोदायै नमः, श्रीमते रामानुजाय नमः, श्रीमते निगमान्तमहादेशिकाय नमः।